श्री नरसिंह मंत्र राज पदस्तोत्रम् श्री ईश्वर उवाच वृत्तोत्फुल्ल विशालाक्षम विपक्षाक्षय दीक्षितम् निनादत्रस्त विश्वाण्डम् विष्णुमुग्रम् नमाम्यहम् सर्वैरवद्यतां प्राप्तम् सफलाघम् दिते सुतम् नखाग्रै सकली चक्रे यस्तं वीरं नमाम्यहम् पादावस्तब्द पातालम् मूर्धाविष्ट त्रिविष्टपम् भुज प्रविष्टाष्ट दिशं महाविष्णुं नमाम्यहम् ज्योतिष्यर्केन्द्र नक्षत्र ज्वलनादीन्यनुक्रमात् ज्वलन्ति तेजसायस्य तं ज्वलन्तं नमाम्यहम् सर्वेन्द्रियैरपि विना सर्वं सर्वत्र सर्वदा जानाति यो नमाम्याद्यं तमहं सर्वतोमुखम् नरवत्सिंहवच्चैव रूपं यस्य महात्मनः महाचटं महादंष्ट्रं तं नृसिंहं नमाम्यहम् यन्नामस्मरणाभेदा भूतवेताल राक्षसा रोगाद्याश्च प्रणश्यन्ति भीषणं तं नमाम्यहम् सर्वोपेयं समाश्रित्य सकलं भद्रमश्नुते श्रिया च भद्रया जुष्टो यस्तं भद्रं नमाम्यहम् साक्षात् स्वकाले सम्प्राप्तं मृत्युं शत्रुगणानपि भक्तानां नाशयेद्यस्तु मृत्यु मृत्युं नमाम्यहम् नमस्कारात्मकं यस्मै विदायात्मनिवेदनं त्यक्तदुःखोऽखिलान् कामान् नश्नुते तं नमाम्यहम् दासभूतः स्वतः सर्वे ह्यात्मानः परमात्मनः अतोऽहमपि ते दास इति मत्वा नमाम्यहम् शङ्करेणादरात् प्रोक्तम् पदानां तत्त्वमुत्तमं त्रिसंध्यं य पठेत् तस्य श्रीर्विद्यायुश्च वर्धते इति पाञ्चरात्र आगमीय अहिर्बुद्न्य संगितात् श्री नरसिंह मंत्र राजपदस्तोत्रम् संपूर्णम्।